कदाचित् गोपालान् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादि पशुपान् पृच्छः को वायं जनक भवतामुद्यम इति। बभाषे नन्दस्त्वां सुतननु विधेयो मघवतो मघो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरै भवनाः सरसं धिगेतन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितं महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणिदेवा क्षितितले ततस्तेऽप्याराध्या इति जगदि धत्वं निजजनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपा द्विजेन्द्रानर्चन्तो बलिमददुरच्छैः क्षितिभृते व्यथुः प्रादक्षिण्यं सुभृशमनमन्नादरयुतास्त्वमादशैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवं तान् किमिह विदधं मे निगदितं गिरीन्द्रोऽनन्वेष्य स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जहृषुरखिल गोकुलजुषः परिप्रीता याता खलु भवदुपेता व्रजजुषो व्रजं यावत्तावन्निजमखविभङ्गं निशमयन् भवन्तं जानन्यप्यधिगरजसाक्रान्तहृदयो न सेहे देवेन्द्रस्त्वदुपरचितात्मोन्नतिरपि मनुष्यत्वं यादो मधुभिदभिदेवेष्वविनयं विधत्ते चेन्नष्टस्त्रिदश सदसां कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिलमघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्तेनैरन्तर्दहनमरुदादैर्विहसितो भवन्मायानैव त्रिभुवनपते मोहयति कम् सुरेन्द्रः क्रुद्धश्चेत् द्विजकरुणया शैलकृपयाप्यनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो खिन्नायतो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीशप्रणुद मुरवैरिन् मम गदा